गौरीन्निमाय सलिलानि क्षत्रे गपदे द्विपदे साचतुष्पदे अष्टापदे नवपदे बभूवशे सहस्राक्षरा परमेभ्यो मन्ना। ओम नमो भगवते रुद्राय। नमः ककुभाया निषङ्गिने एस्तेन नमः कृष्णायितायिधावादे सत्त्वानां पदाये नमो नमः सहामानाय निव्याधिना आव्याधिनीनां पदाये नमः। नमः ककुभागानिषङ्गिने एस्तेनानां पदाये नमो नमो निचेरवे परिचरागारण्यानां पदाये नमः। नमो वञ्चाते परिवञ्चाते स्थायूनां पदाये नमो नमो निषङ्गिन इषतिमते तस्काराणां पदाये नमः। नमः सृगायेभ्यो जगाग्गोदभ्यो मुष्टदां पदाये नमो नमो सुमद्भ्यो नप्तञ्जरद्भ्यो विक्रन्तानां पदाये नमः। नमः उष्णीशने गिरिचराय कुलञ्चानां पदाये नमो नमः इषमद्भ्यो आतन्वायिभ्यश्च वो नमः। नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयुज्यद्भ्यो सद्भ्यश्च वो नमः। नमः आविसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वभभ्यो जाग्रद्भ्यश्च वो नमः। नमः श्रीगानेभ्यो आसीनेभ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमः। नमः सभाभ्यः सभापादिभ्यश्च वो नमो नमः श्वेभ्यो श्वापदिभ्यश्च वो नमः। नमः आव्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उकाराभ्यस्त्रगाहदेभ्यश्च वो नमः। नमः आगणेभ्यो आगण वो नमो नमो व्रातेभ्यो व्रातापदिभ्यश्च वो नमः। नमो कृत्सेभ्यो कृत्सापदिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमः सेनाभ्यश्च वो नमो नमो आरतिभ्यो अरथेभ्यश्च वो नमः। नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो भगेभ्यश्च वो नमः। नमस्तक्षेभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः अश्वनेभ्यो मृगयभ्यश्च वो नमः। नमः श्वभ्यश्ववादिभ्यश्च वो नमो नमः भवाय च रुद्राय च। नमः शर्वागाय च विश्वपताय च नमो नीलग्रीवाय च श्रुतकण्ठाय च। नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च। नमो आकृतगाय च विष्टाय च नमो मेह्लष्टावाय च सोमते च। नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च। नमो वृद्धाय च वृद्धे च नमो ग्रियाय च प्रथमाय च। नमः आशवे जाजिराय च नमः शीघ्रियाय च शीभ्याय च। नमः ऊर्म्याय च स्मन्याय च नमो नादेगाय च द्वीप्याय च। नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च। नमः मध्यमाय च बगल्माय च नमः जगन्याय च बुद्ध्याय च। नमः सोभ्याय च प्रतिसर्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च। नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिस्रवाय च। नमः आजुषेनाय च चुराधाय च नमः शोराय च विभेदिने च। नमो विल्मने च वदने च नमो वर्मणे च वरोधिने च। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। नमो श्रवे च प्रमदाय च नमो निषङ्गिने च दुधमते च। नमस्तीक्ष्णेशावे च युधने च नमः स्वायुधाय च सुधन्वाने च। नमः श्रुत्याय च मत्याय च नमः कात्याय च नेप्याय च। नमः कुल्याय च सरस्याय च नमो अनादेयाय च वैशन्ताय च। नमः कोप्याय च वड्याय च नमः इन्द्रियाय च तप्याय च। नमो मेघ्याय च विद्युद्याय च नमो वर्ष्याय च वर्ष्याय च। नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च। हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च।
काट्याय च नमः किञ्जोतिराय दक्षयनाय च नमः कवर्तिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो वज्र्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो गोष्ठ्याय च विद्युत्याय च नमो लोप्याय च लप्याय च नमः कुल्याय च तरस्याय च नमो अनादेयाय च वैशन्ताय च नमः कुप्याय च वट्याय च नमः येद्रियाय च दप्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमानाय च विघ्नते च नमः आखितते च प्रखितते च नमः इषकृभ्यो धनुष्कृभ्यश्च वो नमः नमो किरीटेभ्यो देवानागौर्दायेभ्यो नमो आविजन्वत्केभ्यो नमो आविक्षणत्केभ्यो नमः निर्हतेभ्यः मे अन्दादस्पदे दरिद्रनीला लोहिता आसां प्रदानामेषां वासोनां माघेर्मोदानः किञ्चनामामत इमारुद्राय तपसे एकवर्जने क्षयद्वीराय प्रभारामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वं विष्णङ्ग्रामे अस्मिन्नानादुरम् याते रुद्रशिवादना शिवा विश्वाः आभेषति शिवरुदस्याभिषुरीतया नामृतदेवसे परेणो हेते रुद्रस्यावृज्यात् परत्वेषस्यादुरमतिर्महीगात् अवस्थिरामगवद्भ्यस्तनुष्वमिः त्वस्तोकायतनायायमृडया मेधस्तमशिवातमशिवानः सुमनाः मे वृक्षायो धन्निधाय कृत्यं विकीर्द्रिविलोहित नमस्ते अस्तु भगवः सहस्राणि सहस्राणि ये रुद्राजभूम्यास्मिन्माहत्यर्ण वेन्तरिक्षे भवादि सहस्रयोजने वधन्वानिलन्वसे नीलग्रीवाश्चितिकण्ठादिवक्ता रुद्रा उपश्रिताः ये वृक्षेषु जस्मिञ्जारा नीलग्रीवा विलोहिताः देवतां पातिरक्षिणा ऐलवृता आयुर्युदाः येन्नेषु विद्यन्ति पात्रेषु पादोजनाः नमः अस्तु रुद्रेभ्यो ये दिव्येषां वर्षमिषावः तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशेर्धजोदे चेर्दजोर्ध्वा तेभ्यो नमः अस्तु तेन अमृळयन्तु तेन आवन्तु यं दिष्मयश्चानो द्वेषतमेजां जम्भे दद्मः नमः अस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां पाद इषावः तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशेर्दजोदेशेर्दजोद्वा तेभ्यो नमस्ते न मृळयन्तु तेयं दिष्मयश्च नोद्वेषितं भोजं वेदधामि नमः अस्तु रुद्रेभ्यो ये पृथिवी येषां विषावः तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशेर्दजोदेशेर्दजोर्ध्वास्तेभ्यो नमस्ते न मृळयन्तु तेयं दिष्मयश्च नोद्वेषितं भोजं वेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दानां मृत्योर्मुक्षेयमामृताः शिञ्चामे मगश्चामे प्रियञ्चामे कामश्चामे कामश्च मे सोमश्चामे भगश्च मे द्रवीणञ्च मे यन्ता च मे भर्ता च मे दितिश्च मे विष्टं च मे महच्च मे